अनुष्टुप छंदः श्री ललिता परा भट्टारिका महात्रिपुरसुंदरी देवता ऐं बीजं क्लीं शक्तिः सौः कीलकं श्री ललितांबा प्रसाद सिद्धे पारायणे विनियोगः ऐं अंगुष्ठाभ्यां नमः क्लीं तर्जनीभ्यां नमः सौः मध्यमाभ्यां नमः सौः अनामिकाभ्यां नमः क्लीं कनिष्ठिकाभ्यां नमः ऐं करतलकरपुष्पाभ्यां नमः ऐं हृदयाय नमः क्लीं शिरसे स्वाहा सौः शिखायै सौः कवचाय क्लीं नेत्रत्राय औषधाय ऐं अस्त्राय अरुणां करुणातरङ्गिताक्षीं कृतपाशाङ्कुशपुष्पबाणचापाम् अनिमादिभिरावृतां मयूखैः अहमित्येव विभावये भवानीं ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसद्वेम पद्मां वराङ्गीं सर्वालङ्कारयुक्तां सकलमभ्यदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीं सकुङ्कुमविलेपना मलिकचूडिकस्तूरिकां समन्वितपरिस्थितीक्षणां अशेषजनबोधिनी करुणमाल्य घोषेश्वरां जपकुसुमभासुरां जपविदम्बिकां श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहु समन्विता रागस्वरूपपाशाढ्या क्रोधाकाराङ्कुशोज्ज्वला रूपेक्षकोदण्ड पञ्चतन्मात्रसायका चम्पकाशोकपुन्नागा सौगन्धिकलसत्कच कुरविन्दमणिश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजा दलिकस्थलशोभिता मुखचन्द्रकलङ्काभा मृगनाभिविशेषका उदनस्मरमाङ्गल्य गृहतोरणचिल्लिका पुत्रलक्ष्मी परिवाह चलन्मीनावलोचनां नवचम्पकपुष्पाभा नासादण्ड विराजिता ताराकान्ति तिरस्कारिकदम्बमञ्जरी क्लुप्तकर्णपूर्णमनोहरा आटङ्कजुगलीभूता तपनोडुवाण्डल पद्मनागशिला दक्ष परिभाविकपूलभूः नवविद्रुमबिम्बश्री न्यक्तारिवदनक्षदा पुष्पाभिषाङ्कुराकारा द्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोदसमाकर्षदिगन्तरा निज संलापमाधुर्य विनिर्भक्षितकच्छति अन्तस्मितप्रभापूरमध्यत्कामेशमानसा अनाकलितसादृश्य विराजिता कामेशबद्धमाङ्गल्या सूत्रशोभितकन्धरा कमिलाङ्गदकेयूरकमनीयभुजान्विता रत्नग्रैवेय चिन्ताकलोकमुक्ता फलान्विता कामेश्वरप्रेमरत्नामणि प्रतिपणस्तनी प्रतिपणस्तनी नाभ्यालवाकरोमाणि लतापरशुभस्वयी लक्ष्यरोमसमुद्रे मध्यमां अरुणारुणकौसम्भवस्त्रं अस्वत्कटीतटे रत्नवीटिकारव्यरसनारामभूषिता कामेशकृष्णाद सौभाग्यमाणिक्यामकुटाकारतानुद्वयविराजिता स्मरतु नाभजङ्गिका इन्द्रगोपपरीक्षिता स्मरतु नाभजङ्गिका गोढा गुल्फा कोठपृष्ठजयिष्णुप्रभान्विता గాయత్రి నువ్వు చెప్పావు కదా ఇప్పుడు మంత్రాలు చదవాలి పొద్దున పూట చదవాల్సింది అసలు మొన్న మేము పోలేరు ప్రతి ఒక్క చెప్ప అంత టేస్ట్
कामाक्षी कामदायिनी देवदर्शन संघात शक्ति सिंहासमन्विता संपत्ति समारूढ़ सिंधुर व्रज सेविता अश्वारूढ़ी सिंहासनोनिवृता चक्रराज रथारूढ़ सर्वायुध परिष्कृता चक्ररथारूढ़